नित्यप्रार्थनाश्लोकगलु ॐ त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय शर्वाय महादेवाय ते नमः महा। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् करचरणकृतं वा कायजं कर्मजं वा श्रवण नयन जंब मानस वापराधम विहितम विहितम वा सर्वमेतक्षमस्व जय जय करुणाब्धे श्री महादेव शंभो जय जय करुणाब्धे श्री महादेव शंभो जय जय श्री महादेव शंभो हरि ओं तत्सत् सवाद